हृद्याय शुद्धविद्याय मध्वाय च नमो नमः। अभ्रमं भङ्गरहितम् अदडं विमलं सदा आनन्दतीर्थमतुलं भजे तापत्रयापहं। ब्रह्मचर्यहरिप्रीतिसुविद्यावादशालिनः इष्टदां कष्टहर्तॄन्नः विद्यामान्या मुनीन् नमः। श्रीगुरुभ्यो नमः। श्रियः पत्ये नित्या गणितगुणमाणिक्यविशदप्रभाझाल्लोलासोपसकला उद्यतमसे जगज्जन्मस्तेम प्रलयरतनाशील उपुषे नमो शेषाम्नाय स्मृतिहृदयदीप्ताय हरये। श्रीगुरुभ्यो नमः। श्रीमता बादरायणेन ब्रह्ममीमांसाशास्त्रं निर्मितं तद्व्याख्यानरूपं श्रीमदानन्दतीर्थैः अनुव्याख्यानरूपम् अस्ति। तत्र एकं वाक्यम् अज्ञानाभावतः शास्त्रं सर्वं व्यर्थी भविष्यति इति। पूर्वपक्षरीत्या तु तेषां प्रमुखम् अज्ञानम् अस्ति, परन्तु निराकरणवेलायाम् आचार्याणां वाक्यम् एवमस्ति, अज्ञानाभावात् शास्त्रं व्यर्थं भवति इति। तदुपरि आक्षेपः भवति, प्रमाणम् अस्ति तत्र अज्ञानं नास्ति इति उक्तं, परन्तु अज्ञानम् अस्ति तत्र प्रमाणमस्ति। पूर्वपक्षरीत्या प्रमाणचतुष्टयमस्ति, प्रत्यक्षम्, अनुमानम्, आगमः, अर्थापत्तिरूप प्रमाणचतुष्टयमस्ति। तथा चेत् अज्ञानाभावात् कथमुक्तम् इति एकः प्रश्नः अत्र भवति। तत्र सुधायां श्रीमत् टीकाकृत्पादैः प्रमाणं कानि इति प्रथमतः निरूप्य तदनन्तरं तादृशप्रमाणानां निराकरणं क्रियते। प्रत्यक्षं प्रमाणम् अहमज्ञः इति अज्ञानविषये, भावरूप अज्ञानविषये प्रमाणं भवति। एवमेव अनुमानं विवादगोचरापन्नं प्रमाणज्ञानं स्वप्राग्भावव्यतिरिक्त स्वविषयावरण स्वनिवर्त्य स्वदेशगतवस्तुन्तरपूर्वकम् अप्रकाशात् प्रकाशकत्वात् अंधकारे प्रथमोत्पन्न प्रभावत् इति इत्यादि अनुमानैः अज्ञानस्य सिद्धिः भवति। एवमेव आगमः तमः आसीत् मायान्तु प्रकृतिं विद्यात् इत्यादि आगमः तत्र प्रमाणं भवति। एवं तदुक्तम् अर्थं न जानामि इति व्यवहार अन्यतानुपत्य अज्ञानसिद्धिः भवति इत्यनेन अर्थापत्तिप्रमाणमस्ति इति तेषां वादः। परन्तु तद् अज्ञानविषये प्रमाणं न भवत्येव इति टीकाकारैः तत्र खण्डनं क्रियते। तत्र प्रत्यक्षम् अहमज्ञः इति प्रत्यक्षस्य विषयः भावरूप अज्ञानमिति नार्थः, किन्तु तत्र ज्ञानाभावः इत्येव अर्थः इति प्रत्यक्षस्य निराकरणं क्रियते। आगमस्यापि मायान्तु प्रकृतिं विद्यादित्यनेन तत्र मायापदेन तत्र अज्ञानमिति अविद्या अज्ञानमिति नार्थः, किन्तु तत्र माया इत्यनेन तत्र प्रकृतिः तत् स्वीकार्य इति तस्य परिहारः क्रियते। तदुक्तमर्थं न जानामि इति व्यवहार अन्यतानुपत्य अज्ञानसिद्धिः भवति इति उक्तं। तत्रापि ज्ञानाभावः विषयः न पुनः अज्ञानं विषयः इति तस्य निराकरणं क्रियते। परन्तु अनुमानस्य निराकरणवेलायां टीकाकृत्पादैः तत्र एकेन वाक्यद्वयेनैव, नाम हेतुनिराकरणेन एवं दृष्टान्तनिराकरणेन अनुमानं तत्र दुष्टं भवति इति निराकरणं क्रियते। परन्तु राघवेन्द्रश्रीमच्चरणैः परिमळे कथ्यते किमिति चेत् तत्र एतादृशस्य विवरणं, नाम खण्डनस्य विवरणं वादावल्यां न्यायामते तत्र दृश्यते इति कथ्यते। तस्य किञ्चित् तत्रत्य किञ्चित् विचारः इदानीं क्रियते। तत्र विवादगोचरापन्नं प्रमाणज्ञानं स्वप्राग्भावव्यतिरिक्त स्वविषयावरण स्वदेशगत स्वनिवर्त्य स्वदेशगतवस्तुन्तरपूर्वकम् अप्रकाशितार्थप्रकाशकत्वात् इत्यनेन अज्ञानसिद्धिः भवति इति उक्तं। परन्तु प्रमाणज्ञानं नाम प्रमाणज्ञानात् तावच्छिन्नं पक्षीकृतं भवति। परन्तु तत्र खण्डनं कथं क्रियते चेत् प्रथमतः पक्षनिराकरणेन, साध्यनिराकरणेन एवं हेतुनिराकरणेन एवं दृष्टान्तनिराकरणेन तत्र अनुमानं दुष्टम् इति प्रथमतः निराकरणं क्रियते। तत्र पक्षः कुतः निरूपितुं न शक्यते इति चेत् प्रमाणज्ञानत्वावच्छिन्नं पक्षः यदि कथ्यते चेत् तादृश प्रमाणज्ञानेषु
सुखज्ञानमपि प्रविष्टं भवति, तत् प्रमाणज्ञानं भवति। तत्र नाम पक्षैकदेशे सुखज्ञाने बाधरूपदोषः तत् सम्भवति इति। तत् प्रथमतः अनुमानस्य तत्र अनुमानस्य निरूपणं किञ्चित् क्रियते। नाम अज्ञानसिद्धिः भवति इति पूर्वपक्षरीत्या कथं भवति चेत् तत्र अन्धकारे प्रथमोत्पन्नप्रभावात् इति दृष्टान्तः कृतः। तत्र अन्धकारे प्रथमोत्पन्नप्रभायाम् अप्रकाशतः अस्ति। यदा यावत्पर्यन्तम् अन्धकारः अस्ति तावत्पर्यन्तं तत्र विषयस्य प्रकाशः न भवति। प्रभा यदा भवति तदानीं तु तत्र विषयस्य प्रकाशः भवति। एवञ्च अप्रकाशतः तत्र अस्ति। एवम् अन्धकारपूर्वकत्वं स्वप्राग्भावव्यतिरिक्तं नाम प्रभाप्राग्भावव्यतिरिक्त स्वविषयावरण नाम प्रभायाः विषयः घटः, आवरकः अन्धकारः अस्ति। तत् स्वनिवर्त्यः नाम प्रभया निवर्त्यः भवति अन्धकारः। एवं स्वदेशगतं नाम यत्र विषयः अस्ति तत्रैव तत्र अन्धकारः अस्ति हेतोः तत्पूर्वकत्वं साधनेन साध्यहेतोः दृष्टान्ते समन्वयः भवति। पक्षेपि तत्र साधनीयः। एवमेव अप्रकाशतप्रकाशकत्वं प्रमाणज्ञाने अस्ति। एवञ्च किञ्चित् वस्तुपूर्वकत्वं साधनीयं। वस्तु नाम तत्र अज्ञानमेव वक्तव्यं। कुतः चेत् स्वप्राग्भावव्यतिरिक्तेन प्रमाणप्राग्भावः वक्तुं न शक्यते एव। अज्ञानं च प्रमाणप्राग्भावव्यतिरिक्तः भवति, स्वविषयावरणञ्च भवति। एवं स्वनिवर्त्यञ्च यदा प्रमाणज्ञानम् उदयति तदानीं तत्र अज्ञानस्य निवृत्तिः भवति इत्यनेन स्वनिवर्त्यमपि भवति, स्वदेशगतमपि अत्र भवति इति हेतोः तादृश अज्ञानपूर्वकत्वं साधनेन अज्ञानसिद्धिः भवति इति तेषाम् आशयः। परन्तु प्रमाणज्ञानमित्यस्य कः अर्थः स्वीक्रियते इति प्रश्नः। तत्र यदि प्रमाणज्ञानं तावच्छिन्नं पक्षीक्रियते चेत् तत्र पूर्वोक्तरीत्या साक्षी नाम सुखज्ञानं प्रविष्टं भवति। सुखज्ञानं साक्षिरूपं भवति। तत्र अज्ञानपूर्वकत्वं वक्तुं न शक्यते एव। कुतः चेत् साक्षिणः अज्ञानस्फोरकत्वम् अस्ति, न पुनः अज्ञाननिवर्तकत्वम्। एवञ्च यदि अज्ञानपूर्वकत्वं साधयेत् चेदपि तादृश अज्ञानञ्च स्वनिवर्त्यः नाम प्रमाणज्ञाने सुखज्ञानेन निवर्त्यं तत्र अज्ञानं न भवत्येव अज्ञानस्फोरकत्वात् साक्षिणः। एवञ्च तद्रूप सुखज्ञानस्यापि अज्ञानपूर्वकत्वं स्वनिवर्त्य अज्ञानपूर्वकत्वं वक्तुं न शक्यते इति हेतोः बाधरूपदोषः अत्र भवति इति। तत्परिहार्थं तत्र सुलभमार्गः अस्ति। तद्भिन्नत्वं निवेश्यते। नाम पक्षे साक्षिभिन्नत्वे हति प्रमाणज्ञानम् इति पक्षीक्रियते। को दोषः चेत् इदानीं तत्र बाधः वक्तुं न शक्यते। तद्भिन्नत्वं नास्ति हेतोः बाधः वक्तुं न शक्यते। परन्तु इदानीं वृत्तिज्ञानं सर्वं वृत्तिज्ञानं तत्र प्रविष्टं भवति। तथा चेत् वृत्तिज्ञानं द्विविधमस्ति, परोक्षवृत्तिः अपरोक्षवृत्तिः इति। तत्र परोक्षवृत्तिमादाय पुनः दोषः वक्तुं न शक्यते, बाधरूपदोषः अत्र वक्तुं शक्यते इति। कुतः चेत् परोक्षज्ञानेन अयं घटः इति शब्दज्ञानेन घटावरणक अज्ञानस्य निवृत्तिः भवति इति वक्तुं न शक्यते एव। एवञ्च परोक्षवृत्तेः अज्ञाननिवर्तकत्वं नास्ति हेतोः पुनः बाधः, स्वनिवर्त्य अज्ञानपूर्वकत्वं नास्ति हेतोः पुनः बाधः सम्भवत्येव इति तत्र स्वीक्रियते। नाम परोक्षवृत्तिस्थले यः विषयः अस्ति तत्र अज्ञानम् अस्ति, तस्य अज्ञानस्य निवृत्तिः, तादृश अज्ञानस्य निवृत्तिः परोक्षवृत्त्या स्वीक्रियते। को दोषः इति चेत् यदि परोक्षवृत्त्या अज्ञाननिवर्तकत्वं स्वीक्रियते चेत् तर्हि परोक्षवृत्तेः अपरोक्षत्वं स्यात् इति आपत्तिः। कुतः चेत् चक्षुरिन्द्रियेण यत्र ज्ञानं भवति तत्र घटस्य ज्ञानं भवति। यदा चक्षुरिन्द्रियेण सन्निकर्षः भवति तदानीं तत्र ज्ञानं यदा उदयति तत्र विषयावच्छिन्न चैतन्यावरक अज्ञानस्य निवृत्तिः अज्ञानस्य निवृत्तिः भवति। एवञ्च तत्रत्य चैतन्यस्य अभिव्यक्तिः भवति इति नियमः। यदि परोक्षवृत्तिस्थलेपि तत्र चैतन्यस्य अभिव्यक्तिः भवति इति यदि स्वीक्रियते चेत् तर्हि तादृशचैतन्यञ्च अपरोक्षैकरसम् इति हेतोः। तथा च अपरोक्षैकरसरूपत्वात् चैतन्यस्य तस्य अभिव्यक्तिः भवति चेत् तर्हि तादृशज्ञानस्य अपरोक्षत्वमेव स्यात्, न पुनः परोक्षवृत्तित्वम्। एवञ्च परोक्षवृत्तेः अपरोक्षत्वं स्यात् इति दोषः भवति। तस्मात् वृत्तिज्ञानस्य प्रवेशः न कार्यः। एवमेव तत्र संवादे तत्र तेषामेव विवरणकालस्य वाक्यमपि तत्र अस्ति। विषयत्वं नानुमेयादौ सुषुप्तिव्यावृत्तिः इति। नाम सुषुप्तिपदेन अज्ञानम् अविद्या स्वीक्रियते, तद्व्यावृत्तिः तत्र अनुमेय नाम अनुमानस्थले वक्तुं न शक्यते। अनुमानं नाम परोक्षवृत्तितात्मकज्ञानस्थलेषु वक्तुं न शक्यते इति तेषामेव पक्षः। तस्मात् परोक्षवृत्त्या अज्ञानस्य निवर्तकत्वं वक्तुं न शक्यते एव इति। तर्हि तद्भिन्नत्वं विशेषं दीयते। नाम परोक्षवृत्तिभिन्नत्वे हति, साक्षिभिन्नत्वे हति, प्रमाणज्ञानमिति पक्षीक्रियते। को दोषः इत्येत् इदानीं पक्षात् बहिर्भूता भवति परोक्षवृत्तिः। तथा चेत् तत्र अप्रकाशितप्रकाशकरूपहेतुरस्ति,
परन्तु स्वनिवर्त्य अज्ञानपूर्वकत्वं वक्तुं न शक्यते इति हेतोः पुनः व्यभिचारः अत्र सम्भवति बाधस्य परिहारे अपि व्यभिचारः तत्र सम्भवति इति अतः तत्परिहारार्थं पुनः मार्गान्तरमस्ति सुलभमार्गः तत्र हेतोः अपि तद्भिन्नत्वं विशेषं दीयते परोक्षवृत्तिज्ञानभिन्नत्वे हति अप्रकाशतः प्रकाशकत्वम् इति हेतुः क्रियते एवं तत्र हेतुरपि नास्ति परोक्षवृत्तौ साध्योपि नास्ति हेतोः दोषावकाशः नासीत् चेत् तर्हि हेतुः इदानीम् अप्रयोजकः इति स्यात् इति आपत्तिः कुतः चेत् परोक्षवृत्तौ अप्रकाशतः प्रकाशकरूपहेतुरस्ति चेदपि स्वनिवर्त्य अज्ञानपूर्वकत्वं साधयितुम् अशक्यश्चेत् हेतुः नाम अप्रकाशतः प्रकाशकत्वं तर्हि परोक्षवृत्त्यात्मकज्ञानेपि अप्रकाशतः विद्यमानत्वेपि तादृशहेतुः अज्ञानं साधयितुम् अज्ञानपूर्वकत्वं साधयितुम् असमर्थः भवत्येव एवञ्च तद्वृत्तिभिन्नत्वं तत्र एवञ्च तद्भिन्नत्वं निवेश्य चेदपि तत्र परिहारः वक्तुं न शक्यते एव इति अप्रयोजकत्वं स चापत्तिः सम्भवत्येव इति किञ्च पुनः तत्र बाधः सति सम्भवति कुतः चेत् इदानीम् अपरोक्षवृत्त्यात्मकज्ञानं प्रक्षीकृतं भवति तादृश अपरोक्षवृत्त्यात्मकज्ञानेषु धर्मज्ञानं ब्रह्मस्थलीय धर्मज्ञानं तत्र प्रविष्टं भवति तत्र एकः नियमः अस्ति सर्वं ज्ञानं धर्मिणि अभ्रान्तम् इति नियमः ज्ञानं भवति चेत् तत्र ज्ञाने धर्म्यंशे तु भ्रमः न भवति इति नियमः इदानीं यत् ब्रह्मात्मकज्ञानमस्ति इदं मृतमित्याग ब्रह्मात्मकज्ञानमस्ति इदमंशस्य धर्म्यंशस्य यद् ज्ञानमस्ति इदम् इति ज्ञानमस्ति तत्र भ्रान्तिः नास्त्येव एवञ्च अज्ञानं नास्त्येव इति वक्तव्यं तत्र अज्ञानं नास्ति एवञ्च धर्मज्ञानं तत्र प्रविष्टं भवति पक्षकोटौ प्रविष्टं भवति तत्र तु अज्ञानपूर्वकत्वं वक्तुं न शक्यते हेतोः पुनः तत्र बाधः सम्भवति इति तत्रापि स्वीक्रियते नाम धर्म्यात्मकज्ञानं यत्र अस्ति तत्रापि स्वनिवर्त्य नाम तादृशधर्मज्ञानं निवर्त्य अज्ञानपूर्वकत्वं स्वीक्रियते को दोषः इति चेत् तथा वक्तुं न शक्यते कुतः चेत् तत् सदर्थ अधिष्ठानज्ञानं तथा च तत्र यदि अज्ञानम् अस्ति कथ्यते चेत् अज्ञानस्य एकं लक्षणमस्ति भावरूपम् अज्ञानस्य लक्षणं किमिति चेत् ब्रह्मोपादानत्वम् इति अपरं लक्षणमस्ति ज्ञाननिवर्तित्वम् इति एकम् एवं ब्रह्मोपादानत्वम् इति अपरं लक्षणमस्ति तादृशलक्षणञ्च इदानीम् अज्ञाने अव्याप्तं भवति कुतः चेत् लोके तु यत्र सदर्थ अधिष्ठानस्य ज्ञानं भवति तत्र अज्ञानं नास्ति इति अवश्यं स्वीकार्यं भवति यदि तस्य ज्ञानं नास्ति धर्म्यंशज्ञानं नास्ति चेत् ब्रह्मः कथं वक्तुं शक्यते इदं मदतम् इति तत्र इदमंशस्य अज्ञातत्वात् कथम् इदम् इति प्रतीतिरपि वक्तुं न शक्यते एव अतः ब्रह्मात्मकज्ञानस्थले तु तत्र धर्म्यंशस्य भ्रमः नास्ति अवश्यं स्वीकार्यं भवति परन्तु इदानीम् अज्ञानं तत्र अस्ति इति कथ्यते परन्तु तत्र ब्रह्मः तत्र नास्ति एवञ्च ब्रह्मोपादानोपलक्षणं धर्म्यंशे विद्यमानस्य अज्ञानस्य वक्तुं न शक्यते इति हेतोः ब्रह्मोपादानोपलक्षणं नास्ति इति अव्याप्तिरूपदोषः भवति तस्मात् धर्म्यंशे अज्ञानं नास्ति इति अवश्यं वक्तव्यं भवति एवञ्च स्वनिवर्त्य अज्ञानपूर्वकत्वम् अत्र वक्तुं न शक्यते तादृशधर्मज्ञानस्य एवञ्च पुनः बाधः अस्त्येव इति तद्भिन्नत्वं विशेषं दीयते पुनः दोषः नास्ति चेत् तर्हि धारावाहिकज्ञानस्थलीय द्वितीयादिप्रमासु पुनः बाधरूपदोषः असिद्धिरपि वक्तुं शक्यते इति कथमिति चेत् इदानीम् प्रभादृष्टान्तः कृतः तादृशप्रभायां तत्र प्रक्रिया एवमस्ति यदा अन्धकारः अस्ति तदानीं प्रभासंयोगेन प्रथमप्रभासंयोगेनैव तत्र अन्धकारस्य निवृत्तिः भवति पुनः द्वितीयप्रभया अन्धकारस्य निवृत्तिः भवति तत्र न शक्यते एव कुतः चेत् तत्र अज्ञानस्य अन्धकारस्य प्रथमप्रभया एव निवर्तत्वात् तस्मात् द्वितीयप्रभायाः अन्धकारनिवर्तकत्वं यथा नास्ति तद्वत् प्रकृतेपि धारावाहिकज्ञानस्थलेष्वपि प्रथमप्रमेयैव अज्ञानस्य निवर्तत्वात् पुनः द्वितीयप्रमायाः अन्धकारनिवर्तकत्वं वक्तुं न शक्यते एव अज्ञाननिवर्तकत्वं वक्तुं न शक्यते एव अज्ञानस्य तत्र अभावात् अतः अज्ञानपूर्वकत्वं द्वितीयादिप्रमासु वक्तुं न शक्यते इति हेतोः पुनः बाधः अस्ति इति किञ्च असिद्धिरूपदोषः सम्भवति कुतः चेत् प्रथमप्रमया यत् प्रकाशितं तत् प्रकाशकत्वं द्वितीयप्रमायाः अस्ति हेतोः प्रकाशतः प्रकाशकत्वमेव अस्ति न पुनः अप्रकाशतः प्रकाशकत्वम् एवञ्च असिद्धिरूपदोषः तत् सम्भवति इति तदानीं पूर्वपक्षिणा तत्र पुनः तत्र आक्षेपः क्रियते तत्र अप्रकाशतः प्रकाशकत्वं वक्तुं शक्यते कथमिति चेत् तक्षणविशिष्ट
अर्थप्रकाशकत्वं वक्तुं शक्यते द्वितीयप्रमायाः नाम प्रथमप्रमय विशेषप्रकाशः भवति सत्यं परं द्वितीयप्रमय यदा ज्ञानं भवति तत्र विषयस्य प्रकाशः यदा भवति तदानीं तादृश द्वितीयक्षणविशिष्ट अर्थस्य प्रकाशकत्वं द्वितीयप्रमायाः वक्तुं शक्यते खलु एवञ्च अप्रकाशितं यत् द्वितीयक्षणविशिष्ट अर्थः तत् प्रकाशकत्वम् अस्ति खलु को दोषः इति चेत् नाम असिद्धिः नास्ति खलु इति चेत् तत्र क्षणविशिष्ट तत् क्षणानां तत्र अप्रत्यक्षत्वमेव तथा चेत् तस्य प्रत्यक्षः एव नासीति उक्तं भवति एवञ्च तद्विशिष्टस्यापि अर्थस्य प्रत्यक्षत्वं वक्तुं न शक्यते एव तथा च प्रकाशकत्वं सूचनां तत्र नास्ति एव अतः किं कार्यं तत्र प्रथमप्रमेयः यत् प्रकाशितं तस्य प्रकाशकत्वम् इति अवश्यं स्वीकार्यं भवति एवञ्च प्रकाशितप्रकाशकत्वमेव अस्ति न पुनः अप्रकाशितप्रकाशकत्वम् इति हेतोः पुनः तत्र असिद्धिः तत्र सम्भवत्येव अतः असिद्धिः अस्त्येव इति उक्तं भवति इति तर्हि तद्भिन्नत्वं विशेषणं दीयते नाम तादृशधारावाहिकज्ञानस्थलीय द्वितीयादिप्रमाभिन्नत्वं पुनः विशेषणं दीयते दोषस्य अवकाशः नासीत् चेत् इदानीं तद्भिन्न नाम पूर्वोक्तविशेषणघटित प्रमाणज्ञानं पक्षीकृतं तादृश प्रमाणज्ञानं अपरोक्षज्ञानं पक्षीकृतं भवति तत्र अपरोक्षज्ञानेषु प्रविष्टम् अन्यज्ञानं नाम अपरोक्षवृत्त्यात्मकज्ञानं स्वीक्रियते एवञ्च नाम जडविषयकज्ञानं स्वीक्रियते तत्र पुनः बाधरूपदोषः सम्भवत्येव इति कुतः इति चेत् जडे तेषां मतरीत्या जडे अज्ञानं नास्ति इति तद्रीत्यैव आचार्याणां वाक्यमस्ति अस्वप्रकाशरूपत्वात् जडे ज्ञानं न मन्यते इत्यनेन जडे अज्ञानं नास्ति इति आचार्याणां वाक्यम् एवं तेषामपि पक्षः तथैव एवञ्च स एव भवति एवञ्च तन्मतानुसारेण जडे अज्ञानं नास्ति एवञ्च जडे अज्ञानं नास्ति चेत् जडविषयक अपरोक्षवृत्तिस्थले तु अज्ञानं वक्तुं न शक्यते एव एवं स्वनिवृत्त अज्ञानपूर्वकत्वं वक्तुं न शक्यते हेतोः पुनः बाधः अस्त्येव अतः अपरोक्षवृत्तिः अत्र पक्षीक्रियते चेदपि बाधरूपदोषः भवति खलु इति प्रश्नः तदुपरि तेषाम् आक्षेपः तत्र बाधदोषस्य परिहारः कर्तुं शक्यते कथमिति चेत् इदानीं चक्षुरिन्द्रियेण घटस्य ज्ञानं यदा भवति अयं घटः इत्याकारः ज्ञानं यदा भवति तदानीं घटावच्छिन्नस्य चैतन्यस्य अभिव्यक्तिः भवति इति नियमः एवञ्च घटावच्छिन्नचैतन्यं अयं घटः इत्याकारः ज्ञानस्य विषयः इति तेषां पक्षः तद् यदा अस्ति तद्वदेव अज्ञानमपि एवं स्वीक्रियते नाम यदा अयं घटः इत्याकारः ज्ञानं भवति तदानीं घटावच्छिन्न चैतन्यावरक अज्ञाननिवृत्तिः भवति इति वक्तुं शक्यते एवञ्च अज्ञानपूर्वकत्वं घटेपि वक्तुं स्वीक्रियतां को दोषः इति घटे नाम घटावच्छिन्न चैतन्यावरक अज्ञाने आवृतम् अज्ञानं स्वीक्रियतां को दोषः एवं तन्निवर्तितं वक्तुं शक्यते खलु इति चेत् इदानीम् अयं घटः इत्याकारः तत्र चैतन्यं भिन्नं तेषां पक्षरीत्यानुसारेण तत्र चैतन्यं तत्र अभिव्यक्तचैतन्यम् इत्यात्मकमिति हेतोः तत्र भिन्नं स्वीक्रियते चेत् दोषस्य अवकाशः नास्ति एवञ्च घटावच्छिन्न चैतन्यावरक अज्ञानम् एकं पटावच्छिन्न चैतन्यावरक अज्ञानं द्वितीयम् इति स्वीकार्यम् अवश्यं स्वीकार्यं भवति यदा चैतन्यं यथा एवं तद्वदेव इदानीम् अज्ञानमपि स्वीकार्यं भवति तथा चेत् यत्र एक अज्ञानपक्षकम् अस्ति तन्पक्षानुसारेण बाधः तथैव अस्ति कुत चेत् यदा घटावच्छिन्न चैतन्यावरक अज्ञानस्य निवृत्तिः भवति तदानीम् अज्ञानस्य निवर्तमानत्वात् सद्यः मोक्षः कुत सर्वत्र अज्ञानस्य निवृत्तिः भवति इति हेतोः सद्यः सर्वेषामपि मोक्षः स्यात् इति आपत्तिः सम्भवति अतः एक अज्ञानपक्षके एतादृशपरिहारः वक्तुं न शक्यते एव किञ्च इदानीम् एतावत्पर्यन्तम् उक्तं चेत् तत्र तादृश अज्ञानं विषयावरकम् अस्ति इति स्वीकृत्य परन्तु विषयावरकमेव इति वक्तुं न शक्यते कुतैः चेत् तत्र चैतन्यञ्च नाम घटावच्छिन्न चैतन्यं यत् अस्ति तस्य स्वप्रकाशकत्वं तेषां पक्षानुसारेण नास्ति अस्वप्रकाशकत्वमेव अस्ति तथा चेत् यत्र स्वप्रकाशकत्वं तत्र प्रकाशः यत्र अस्ति तत्र तु आवरणमस्ति इति वक्तुं शक्यते परन्तु तस्य अस्वप्रकाशरूपत्वात् तत्र प्रकाशः नास्ति हेतोः तत्र अज्ञानस्य आवरणं वक्तुं न शक्यते एव अतः स्वविषयावरणम् इत्यपि तत्र दलं नास्ति इति हेतोः बाधरूपदोषः अत्र सम्भवत्येव इति किञ्च घटावच्छिन्न चैतन्यम् इति स्वीकृत्य इदानीम् उक्तं तादृशविषय घटावच्छिन्न चैतन्यम् अयं घटः इति ज्ञानस्य विषयः इति स्वीकृत्य एतावत्पर्यन्तम् उक्तं परन्तु तत्र चैतन्यम् अयं घटः इत्याकारक ज्ञानस्य विषयः घटावच्छिन्न चैतन्यम् इत्यपि वक्तुं न शक्यते इति कुतः इति चेत् इदानीं घटज्ञानं भवति तत्र तत्पक्षानुसारेण लोके तु घटज्ञानं भवति घटज्ञानं कुतः भवति चेत् घटे तु
महत्त्वम् उद्भूतरूपमस्ति, महत्त्वमस्ति, अतः चक्षुरिणे तस्य ज्ञानं वक्तुं शक्यते। परन्तु चैतन्ये तु उद्भूतरूपत्वमपि नास्ति, महत्त्वमपि नास्ति। तथा चेत् चक्षुरिन्द्रियेण तादृश अयङ्घटः इति ज्ञानस्य विषयः चैतन्यं, तस्य चक्षुर्जन्यज्ञानविषयत्वं कथं वक्तुं शक्यते? अतः किमायतमिति चेत् अयङ्घटः इत्याकारज्ञानस्य विषयः यदि चैतन्यं विषयः भवति चेत् तदा अज्ञानं वक्तुं शक्यते। परन्तु इदानीं चैतन्यमेव वक्तुं न शक्यते। घटावत् चैतन्यं चक्षुर्जन्यज्ञानविषयः भवति इति वक्तुमेव न शक्यते इति हेतोः तत्पक्षः खण्डितः भवत्येव इति। तत्र उद्भूतरूपवत्वं, महत्त्वं चक्षुर्जन्यज्ञानविषयत्वे अप्रयोजकं भवति। यदा चन्द्रग्रहणवेलायां राहोः प्रत्यक्षः भवति, तत्र यद्यपि राहोः रूपमपि नास्ति, एवं महत्रूप तत्र गुणोपि नास्ति इति हेतोः तस्य प्रत्यक्षः कथं भवति? परन्तु चन्द्रावच्छिन्नस्य राहोः प्रत्यक्षः तत्र भवति। तथा च रूपभावेपि यथा राहोः प्रत्यक्षः भवति, तद्वदेव चैतन्येपि रूपस्य अभावेपि चैतन्यस्य चक्षुर्जन्यज्ञानविषयत्वं स्वीक्रियतां को दोषः इति चेत् तत्र परिहारद्वयं। तत् दृष्टान्तः न इति एकः पर्यायः। कुतः चेत् तत्र राहोः रूपं स्वीक्रियते, नीलरूपम् अस्ति इति स्वीक्रियते, एवञ्च चक्षुर्जन्यज्ञानविषयत्वं वक्तुं शक्यते। एवमेव यदि राहोः रूपं नास्ति इति स्वीक्रियते चेत् अस्तु नाम, परन्तु राहुदृष्टान्तेन यथा चैतन्यस्य चक्षुर्जन्यज्ञानविषयत्वाभावः साध्यते, चक्षुर्जन्यज्ञानविषयत्वं यदा साध्यते, तद्वदेव आकाशदृष्टान्तेन तदभावोपि साधयितुं शक्यते। चक्षुर्जन्यज्ञानविषयत्वाभावोपि आकाशदृष्टान्तेन वक्तुं शक्यते। कुतः चेत् आकाशे तु रूपं नास्ति, परन्तु एवञ्च चक्षुर्जन्यज्ञानविषयत्वमपि तत् नास्ति। तद्दृष्टान्तानुसारेण चैतन्येपि रूपस्य अभावात् चक्षुर्जन्यज्ञानविषयत्वं नास्ति इत्यपि वक्तुं शक्यते। अतः तत्र यदि राहुदृष्टान्तेन तथा कथ्यते चेत् आकाशदृष्टान्तेन तदभावोपि वक्तुं शक्यते इति हेतोः चक्षुर्जन्यज्ञानविषयत्वं नास्ति इत्येव आयातं भवति। एवञ्च अयङ्घटः इत्याकारकज्ञानस्य घटावत् चैतन्यं विषयः भवति इति वक्तुं न शक्यते एव इति उक्तं भवति इति। किञ्च एतादृश उपादनेन तत्र प्रयोजनान्तरमस्ति। लोके तु अयङ्घटः इति शब्दजन्यज्ञानेन शब्देन जायमानस्य ज्ञानस्य एवं चक्षुरिन्द्रियेण जायमानस्य अयङ्घटः इत्याकारकज्ञानस्य विषयभेदः नास्ति इति लोके दृष्टः। नाम अयङ्घटः इति ज्ञानस्य यः विषयः घटः, स एव नाम शब्दजन्यज्ञानेन यः विषयः स एव चक्षुर्जन्यज्ञानस्यापि अयङ्घटः इत्याकारकज्ञानस्यापि स एव विषयः भवति इति लोके दृष्टः। एवञ्च विषयभेदप्रतीतिः नास्ति लोके तु। तादृशप्रयोजनम् इदानीम् उक्तं भवति। कुतः चेत् तत्र यदि अयङ्घटः इत्याकारक चक्षुर्जन्यज्ञानस्य घटावत् चैतन्यं विषये कथ्यते चेत् तर्हि परोक्षवृत्त्यात्मकज्ञाने तु चैतन्यं विषयः, अपरोक्षवृत्तिज्ञानस्थले तु चैतन्यं विषयः, परोक्षवृत्तिज्ञानस्थले तु घटः विषय इत्यनेन विषयभेदः स्यात् इति आपत्तिः सम्भवति। अतः तत्र चैतन्यं विषयः न भवति इति अवश्यं स्वीकार्यम्। एवञ्च लोके यः विषयभेद अप्रतीतिः अस्ति तदपि अप्रतीतिः या अस्ति सापि इदानीं युज्यते एव इति। तथा च परोक्षवृत्तेः अथवा अनात्मविषयक अपरोक्षवृत्तिज्ञानं स्वीकृत्य तत्र दोषः तत्र बाधरूपदोषः सम्भवत्येव। अतः तत्र एतादृश अनुमानेन अज्ञानं साधयितुं न शक्यते एव इति। तर्हि पर्यवसितम् एवम् उक्तं भवति। आत्मविषयक अपरोक्षज्ञानम् इति पक्षीक्रियते। को दोषः इदानीं? कुत्रापि दोषस्य अवकाशः नास्ति इति चेत् यदि आत्मविषयक अपरोक्षवृत्तिज्ञानम् इति स्वीक्रियते चेत् यद्यपि तत्र समन्वयः भवति, व्यभिचारदोषः अत्र भवति। कुतः चेत् अनात्मविषयक अपरोक्षज्ञानस्य इदानीं पक्षात् बहिर्भावः अस्ति, तद्व्यावृत्तम् इदानीं। तथा चेत् तत्र अप्रकाशितप्रकाशकत्वरूप तत्र हेतुरस्ति, साध्यं नास्ति, सन्निवात्य अज्ञानपूर्वकत्वं नास्ति हेतोः, पुनः व्यभिचारः सम्भवत्येव। अतः आत्मविषयक अपरोक्षवृत्तिः स्वीक्रियते चेदपि व्यभिचारः सम्भवति इति। तर्हि तत्परिहारात्मकं पुनः हेतु आत्मविषयकत्वं विशेषं दीयते। एवञ्च अप्रकाशितप्रकाशकत्वरूप तादृशदलस्य सद्भावेपि जडविषयक अपरोक्षवृत्तौ आत्मविषयकरूपदलस्य तत्र अभावात् तत्र व्यभिचारस्य अवकाशः नास्ति इति कथ्यते चेत् तर्हि इदानीम् आत्मविषयकत्वे सति अप्रकाशितप्रकाशकत्वं हेतुः कृतः। तथा चेत् पक्षे तु समन्वयः सम्भवति। दृष्टान्तः तत्र अस्ति, प्रभातः दृष्टान्तः, तत्र आत्मविषयकत्वं कथं वक्तुं शक्यते? अतः
आत्मविषयकत्वं निवेशनं तत्र विशेषं दीयते चेत् तत्र दोषः सम्भवति। तस्मात् एतादृश अनुमाने नाम पक्षः तत्र कः इति निरूपितुं न शक्यते इति हेतोः तादृशप्रमाणज्ञानं पक्षीकृत्य एवञ्च आत्मविषयक अपरोक्षवृत्तिमादाय अपि तत्र दोषः परिहर्तुं तत्र बाधरूपदोषः विविधरूपदोषः तत्र सम्भवति इति हेतोः तत्र पक्षः निरूपयितुं न शक्यते इत्येव आयातम् इति। एवञ्च पक्षस्य निराकरणं कथं भवति? साध्यमस्ति तत्र स्वप्राग्भावव्यतिरिक्त स्वविषयावरण स्वनिवर्त्य स्वदेशगतवस्त्वन्तरपूरकम् इति तत्र अस्ति। परन्तु एतादृशसाध्यमपि वक्तुं न शक्यते इति। कुतः चेत् प्रथमं विशेषणं स्वप्रागव्यतिरिक्तत्वं विशेषणं दत्तं। कुतः चेत् तत्र प्रमाणज्ञानप्रागममादाय तत्र अर्थान्तरपरिहारार्थं यदि तादृशदलस्य अभावे तु स्वविषयावरण स्वनिवर्त्य स्वदेशगतवस्त्वन्तरपूरकम् इत्येव साध्यं क्रियते चेत् तर्हि पक्षे समन्वयवेलायां प्रमाणप्रागभावमादाय अर्थान्तरदोषः सम्भवति। कुतः चेत् प्रमाणप्रागभावः स्वविषयावरणं यावत्पर्यन्तं प्रागभावः अस्ति तावत्पर्यन्तं ज्ञानं नोदेति इति हेतोः विषयावरणं भवति। स्वनिवर्त्यं प्रमाणज्ञानेन प्रागभावस्य प्रमाणज्ञानप्रागभावस्य नाशः भवति इति हेतोः निवर्त्योपि भवति प्रमाणज्ञानप्रागभावः। एवमेव स्वदेशगत अतः प्रागभावध्वंसयोः स्वप्रतियोगी समवायि कारणवृत्तित्वम् इति नियमः इति हेतोः यत्र प्रतियोगी अस्ति प्रमाणज्ञानं यत्र अस्ति तत्रैव प्रमाणज्ञानप्रागभावः अस्ति इति हेतोः स्वदेशगतत्वमपि तत्र अस्ति इति हेतोः तादृशप्रागभावमादाय अर्थान्तरदोषः भवति। अतः तत्र प्रागभावव्यतिरिक्तं विशेषणं दत्तं, परन्तु तस्य आवश्यकता नास्ति इति। कुतः चेत् तेषां पक्षः एवं ज्ञानम् अज्ञानस्य एव निवर्तकम् अन्यस्य निवर्तकं न भवति तेषां पक्षः। तथा चेत् इदानीं यदि प्रमाणज्ञानप्रागभावः यदि स्वीक्रियते चेत् यद्यपि स्वविषयावरणं भवति परन्तु स्वनिवर्त्यः प्रागभावः न भवत्येव। कुतः चेत् तेषां पक्षः ज्ञानम् अज्ञानस्यैव निवर्तकम् अन्यस्य निवर्तकं न भवत्येव। एवञ्च प्रमाणज्ञानेन अज्ञानस्य निवृत्तिः भवति न पुनः प्रमाणज्ञानप्रागभावस्य। एवञ्च स्वनिवर्त्यपदेन तस्य व्यावृत्तिः सम्भवति। अतः पुनः स्वप्रागभावव्यतिरिक्तं विशेषणं व्यर्थं भवत्येव इति। किञ्च तत्र अभावव्यतिरिक्तत्वम् इत्येव अलं तत्र नाम स्वप्राक् इति विशेषणं व्यर्थं भवति इति। कुतः चेत् यदि स्वप्राक् इति विशेषणं न दीयते चेत् तर्हि प्रागभावमादाय अर्थान्तरता इति वक्तुं न शक्यते एव। प्रागभावोपि अभावः इति हेतोः तद्व्यतिरिक्तं नास्ति इति हेतोः तस्य सङ्ग्रहः न भवत्येव इति। परन्तु अभावपदस्य ध्वंसः इति अर्थः स्वीक्रियते। एवञ्च ध्वंसव्यतिरिक्तत्वम् अभावस्य अस्ति प्रागभावस्य अस्ति खलु पुनः प्रागभावमादाय अर्थान्तरता अस्ति खलु चेत् तत्र यत्र सामान्येन कथ्यते तस्य विशेषार्थं स्वीकृत्य दोषः न कथनीयः। तथा चेत् असिप्रसङ्गः भवति। पर्वतः वन्यमा धूमादि कथ्यते चेत् धूमपदस्य नीलधूमम् इति महानसी धूमः इति स्वीकृत्य महानसी धूमः पर्वते नास्ति असिद्धिरूपदोषः इत्यपि अतिप्रसङ्गः स्यात्। अतः सामान्यपदस्य विशेषार्थं स्वीकृत्य कुत्रापि दोषः न कथनीयः। तथा चेत् प्रकृतेपि अभावपदस्य अभावत्वावच्छिन्नमित्येव अर्थः न पुनः ध्वंसः इत्यर्थः। एवञ्च अभावव्यतिरिक्तं विशेषण दत्ते इति दानेन प्रागभावस्य व्यावृत्तिः भवति। पुनः स्वप्राक् इति विशेषणं व्यर्थं भवति इति। तथा न तत्र तत्र नियमः अस्ति स्वसमानाधिकरणधर्मान्तरे वैयत्तमिति नियमः। यत्र स्वसमानाधिकरण धर्मः यत्र अस्ति तत्रैव वैयत्तं वक्तुं शक्यते। परन्तु अत्र तथा वक्तुं न शक्यते। नाम अभावव्यतिरिक्तम् इति नाम अभावव्यतिरिक्तम् इत्यस्य अभावभेदः इत्यर्थः। स्वप्रागभावव्यतिरिक्तम् इत्यस्य स्वप्रागभावभेदः इत्यर्थः। भेदयोः परस्परभेदः अस्ति इति। कुतः चेत् अभावव्यतिरिक्तत्वम् इत्यस्य अभावभेदः इत्यस्य अर्थः अभावत्वपर्याप्त अवच्छेदक प्रचोदक अभावत्वम् इत्यर्थः तत्र अस्ति। एवं स्वप्रागभावव्यतिरिक्तम् इत्यत्र स्वप्राक्त्व अभावत्व उभयपर्याप्त अवच्छेदक प्रचोदक अभावत्वं तत्र अस्ति।
एवञ्च स्वपदेन यदि अभावत्व पर्याप्त अवच्छेदक स्वप्रतियोगिताक अभावत्व पर्याप्त अवच्छेदक प्रतियोगिताक अभावत्वं स्वपदेन स्वीक्रियते चेत् तद अधिकरणे यदि स्वप्राक्त्व अभावत्व उभयपर्याप्त अवच्छेदक प्रतियोगिताक अभावत्वम् अस्ति चेत् तर्हि धर्मान्तरगणितं भवति, अतः स्वप्राक् इति व्यर्थं भवति इति वक्तुं शक्यते। परन्तु तत्र गणितं न भवति, अतः अखण्डाभावः, अतः वैयत्तं कथं शङ्क्यते इति प्रश्नः। स्वप्राक् इति व्यर्थं भवति इति कथं शङ्क्यते इति प्रश्नः। स्वप्राक् इति व्यर्थं भवति इति कथं भवति इति प्रश्नः इति चेत् तत्र एतादृशपरिहारः तत् परिष्कारवेलायां वक्तुं शक्यते। परन्तु इदानीं तत्त्वनिर्णयवेलायां तु एतादृशवैयक्तिकदोषः नाम तत्र व्यर्थं न भवति इति नाम लघुना यत्र निर्देशः कर्तुं शक्यते तत्र गुरुणा निर्देशः न युक्तः एव। एवञ्च तत्त्वनिर्णयवेलायां तु लघुना निर्देशः एव कार्यः, एवञ्च अभावव्यतिरिक्तपदेनैव तस्य व्यावृत्तिः सम्भवति। अतः पुनः स्वप्राक् इति विशेषणं व्यर्थमे भवति इत्यनेन स्वप्राक् इत्यस्य वैयत्यम् इति। एवं स्वविषयावरणम् इति अस्ति, तत् तादृशदलस्यापि आवश्यकता नास्ति इति। कुतः चेत् स्वविषयावरणम् इत्यत्र विषयम् आवृत्य वर्तते इति, परन्तु जडे कथं वक्तुं शक्यते इदं? कुतः चेत् जडे अज्ञानमेव वक्तुं न शक्यते, अज्ञानं नास्ति हेतोः, अज्ञान आवरकम् अस्ति इति वक्तुं न शक्यते एव। एवञ्च जडे अज्ञानस्य अभावात् अज्ञानपूर्वकत्वं वक्तुं न शक्यते, नाम स्वविषयावरणम् इत्यनेनैव तस्य व्यावृत्तिः सम्भवति, अज्ञानस्यापि व्यावृत्तिः सम्भवति। अतः तत्र तादृशदलं नाम स्वविषयावरणम् इति कथनेन अज्ञानस्यापि व्यावृत्तिः सम्भवति, अतः बाधरूपदोषः तत्र भवति। तस्मात् स्वविषयावरणम् इति व्यर्थमेव भवति इति। किञ्च तथापि यदि कथ्यते चेत् आवरणम् इत्येव अलम् इत्यनेनैव तस्य सङ्ग्रहः भवति। यदि अज्ञानम् आवरणं भवति स्वीक्रियते चेदपि आवरणम् इत्यनेन वक्तुं शक्यते, स्वविषयपदम् इति पुनः व्यर्थं स्यात् तावत् तत्रापि दोषः सम्भवत्येव इति। एवमेव स्वनिवत्यम् इति तृतीयं विशेषणं, तस्यापि वैयक्त्यमेव। कुतः चेत् एकः परिहारः तत्र पूर्वं तत्र स्वविषयावरणम् इत्यत्र पुनः तेषां पक्षानुसारेण अर्थान्तपरिहारे तस्य विशेषणं दत्तं। कुतः चेत् तत्र स्व उत्पादक अदृष्टमादाय पुनः दोषः सम्भवति, तद् व्यावृत्तं अपेक्षते इति चेत् स्व उत्पादक अदृष्टमादाय अर्थान्तः वक्तुं न शक्यते एव। कुतः चेत् स्वनिवृत्तपदेन तस्य व्यावृत्तिः सम्भवति खलु, ज्ञानम् अज्ञानस्य निवर्तकं तेषां पक्षः। एवञ्च स्व उत्पादक अदृष्टं यदस्ति तत् अज्ञानरूपं न भवत्येव, अज्ञानभिन्नं भवति, अतः तद् निवर्तकत्वं वक्तुं न शक्यते एव, तद्दलेनैव तस्य व्यावृत्तिः सम्भवति, अतः तद् व्यर्थमेव भवति इति तत्र परिहारः इति। एवं स्वनिवर्त्यम् इत्यस्ति, तस्यापि वैयक्त्यं कथम् इति चेत् तत्र वृत्तिः चिदुपरागार्ता इति एकं मतं। तद्पक्षानुसारेण अज्ञानस्य तत्र वृत्तेः उपयोगः कः चेत् चित्तसम्बन्धार्थं विषयेन साकं चित्तः सम्बन्धः अपेक्षते, तदर्थमेव वृत्तेः अपेक्षा। नाम तेन किमायत्तम् अज्ञाननिवर्तकत्वं तस्य नास्ति इति उक्तं भवति। घटप्रकाशकज्ञानस्य इति वक्तव्यं, न पुनः एतादृशवृत्तेः तथा वृत्तिः चिदुपरागात् इति मते तु वृत्तेः अज्ञाननिवर्तकत्वं नास्ति। अथवा मतान्तरमस्ति, किमिति चेत् घटाकारवृत्त्या तत्प्रथमे चैतन्येन वा घटाभिव्यक्तिः भवति, तादृश घटावत् चैतन्यस्य अभिव्यक्तिः भवति। एवञ्च तादृशघटप्रकाशक तत्र एतादृशपक्षे वक्तुं शक्यते चेत् तत्रापि वक्तुं न शक्यते। कुतः चेत् तत्र इदानीं पक्षः घटप्रकाशकज्ञानं नाम अभिव्यक्तिचैतन्यं तत्र पक्षः इति वक्तव्यं। तस्य तु अभिव्यक्तिचैतन्यस्य तु अज्ञाननिवर्तकत्वं नास्त्येव। कुतः इति वृत्त्या नाम प्रतिबिम्बितचैतन्येन वा अथवा घटाकारकवृत्त्या तस्य निवर्तकत्वमस्ति, न पुनः एतादृशघटप्रकाशकज्ञानस्य नाम घटावच्छिन्न घट अभिव्यक्तचैतन्यस्य घटे अभिव्यक्तचैतन्यस्य अज्ञाननिवर्तकत्वं नास्त्येव। एवं स्वनिवर्त्यस्य इति पदस्यापि नाम बाधरूपदोषः भवति। यदि निवेशते स्वनिवर्तकत्वम् इति विशेषं दीयते चेत् अज्ञानस्य स्वनिवर्तकत्वं नास्ति हेतोः तद् बाधरूपदोषः सम्भवत्येव इति, अतः तद्विशेषणमपि व्यर्थमेव भवति इति। एवमेव अन्तिमं विशेषणं स्वदेशगतत्वम् इति विशेषणमस्ति। वस्तुनि तस्यापि वैयक्त्यमेव। कुतः चेत् अज्ञानं कुत्र अस्ति इत्येतत् तेषां पक्षे एकं वाक्यमस्ति, आश्रयत्व विषयत्वभागिनी निर्विशेषचित्तेव केवला इति। एवञ्च अज्ञानं कुत्र अस्ति चेत् निर्विशेषचितिः अस्ति, न पुनः कुत्र यत्र प्रमाणज्ञानम् अस्ति तत्र वक्तुं न शक्यते एव इति।
एवञ्च तत्र तादृशविशेष नाम स्वदेशगतत्वम् इति निवेश्य चेदपि तत्र अज्ञानस्य सङ्ग्रहः न सम्भवत्येव। तथा च तादृशदस्य वैयत्त्यम् अस्ति एव। तथा च विशिष्टचतुष्टयस्यापि वैयत्त्यम् अस्ति। तथा च एतादृशसाध्यं स्वीकृत्यापि अज्ञानस्य साधनं कर्तुं न शक्यते एव इति। किञ्च अप्रकाशितप्रकाशकत्वम् इति हेतुरस्ति, तदपि वक्तुं न शक्यते। प्रकाशकत्वम् इति अस्ति, तस्य अर्थः कः इति प्रश्नः। तत्र सप्तधा विकल्पः कर्तुं शक्यते। ज्ञानत्वं वा ज्ञानहेतुत्वं वा अथवा साक्षात् परम्परया वा व्यवहारहेतुत्वं मात्रं वा अथवा तमोनिवर्तकत्वम् अथवा आवरणनिवर्तकत्वम् अथवा अज्ञान अंधकार अन्यतनिवर्तकत्वम् अथवा प्रकाशकशब्दवाच्यत्वम् इति सप्तधा विकल्पः कर्तुं शक्यते। परन्तु किमपि वक्तुं न शक्यते एव इति। कुतः चेत् प्रथमपक्षः तत् ज्ञानत्वम् इति विकल्पः कृतः। ज्ञान नाम प्रकाशकत्वं नाम ज्ञानत्वम् इति अर्थः। इति ज्ञानत्वम् इति कथ्यते चेत् पक्षे प्रमाणज्ञाने वक्तुं शक्यते ज्ञानत्वम् अस्ति, परन्तु दृष्टान्ते प्रभायां ज्ञानत्वं नासीति दृष्टान्ते साधनवैकल्यदोषः अत्र सम्भवति इति। अतः ज्ञानहेतुत्वम् इति वक्तव्यं। ज्ञानहेतुत्वम् इति कथ्यते चेत् पक्षे नास्ति, असिद्धिरूपदोषः। किञ्च इन्द्रियव्यभिचारः कुतः चेत् अप्रकाशितात् प्रकाशकत्वम् इत्यस्य ज्ञानहेतुत्वम् इति अर्थः स्वीकृतः। इन्द्रियज्ञानहेतुत्वम् अस्ति, परन्तु तत्र अज्ञानपूर्वकत्वं वक्तुं न शक्यते इति हेतोः व्यभिचारः तत्र सम्भवति इति। अतः इन्द्रियव्यभिचारः अस्ति हेतोः द्वितीयपक्षः न युज्यते। अत एव न तृतीयः। कुतः चेत् तृतीयपक्षः साक्षात् परम्परया वा व्यवहारहेतुत्वं परम्परया इन्द्रियादौ अस्ति। एवञ्च इन्द्रियादौ तादृश हेतुरस्ति, साध्यं नास्ति, अतः पुनः व्यभिचारः भवत्येव। तृतीयविकल्पोऽपि न युज्यते। अतः तमोनिवर्तकत्वम् इति वक्तव्यं। तमोनिवर्तकत्वम् इति तमपदेन किं स्वीक्रियते? अज्ञानं स्वीक्रियते वा अन्धकारः स्वीक्रियते वा? ज्ञानं स्वीक्रियते चेत् दृष्टान्ते साधनवैकल्यम्, अन्धकारः स्वीक्रियते चेत् असिद्धिरूपदोषः। अतः तमपदे किञ्च उभय अनुगतं तमस्त्वं स्वीक्रियते चेत् उभय अनुगतं तमस्त्वं नास्त्येव। अतः तमोनिवर्तकत्वम् इति पक्षः न युज्यते। तर्हि आवरणनिवर्तकत्वं नाम अज्ञानम् इत्यर्थः। तथा चेत् आवरणम् इत्यस्यापि तत्रापि पुनः आवरणं पदेन किं स्वीक्रियते? अन्धकारो वा अथवा अज्ञानं वा? स एव दोषः पुनः अस्त्येव। अतः उभयमपि स्वीकर्तुं न शक्यते एव। तर्हि षष्ठपक्षः नाम अज्ञान अंधकार अन्यथा निवर्तकत्वम् इति वक्तव्यं। तथा चेत् साध्य अवैशिष्टदोषः सम्भवति इति। कुतः चेत् तत्र साध्यम् अज्ञानपूर्वकत्वं साध्यं नाम अज्ञानपूर्वकत्वं साधनीयं, तदेव साध्यं भवति। परन्तु अज्ञानम् इदानीम् एतावत्पर्यन्तं न सिद्धमेव, सन्दिग्धम् अस्ति। इदानीं यदि हेतौ अपि यदि प्रकाशकत्वम् इत्यस्य अज्ञान अंधकार अन्यथा निवर्तकत्वं स्वीक्रियते, अज्ञानं प्रविष्टं भवति, अज्ञानस्य सन्दिग्धत्वम् अस्ति। एवं साध्यहेतोः पुनः ऐक्यं स्यात् इति नाम उभयत्रापि एकैव दोषः सम्भवति, सन्दिग्धरूपदोषः अत्र अस्त्येव इति। अतः अज्ञान अंधकार अन्यथा निवर्तकत्वम् इति पक्षः न विद्यते। तर्हि प्रकाशकशब्दवाच्यत्वम् इति अर्थः स्वीक्रियते। को दोषः इति चेत् प्रथमदोषः तत्र उभय नाम प्रभायां ज्ञाने उभयत्र विद्यमानं प्रकाशकत्वं भिन्नं भिन्नम् इत्यनेन तस्य व्यावृत्तिः सम्भवति। तथापि यदि स्वीक्रियते चेत् तर्हि नाम एवम् उक्तं भवति तत्र प्रकाशकशब्दवाच्यत्वं यदि शब्दवाच्यहेतुत्वम् इत्यर्थः स्वीक्रियते चेत् तर्हि इदानीम् उभयत्र अस्ति इति वक्तव्यं। कुत्र? प्रभायामपि अस्ति, प्रमायामपि एतादृशशब्दहेतुत्वम् अस्ति इति स्वीकृत्य परिहारः कार्यः भवति। परन्तु तथा च अतिप्रसङ्गः भवति। नाम शब्दहेतुत्वेन यदि तथा परिहारः क्रियते चेत् अतिप्रसङ्गः अस्ति। नाम इदानीं गोशब्दवाच्यत्वं धेनौ अस्ति, तत्र शृङ्गम् अस्ति, तद्दृष्टान्तानुसारेण पृथिवी शृङ्गवती गोशब्दवाच्यत्वात् इत्यनेन गोशब्दवाच्यत्वं पृथिव्याम् अस्ति, शृङ्गवत्वं स्यात्, पृथिव्यामपि शृङ्गं स्यात् इति आपत्तिः सम्भवत्येव। अतः शब्दवाच्यत्वसाम्येन कुत्रापि तत्र साध्यं साधयितुं न शक्यते एव। प्रकृतेऽपि किमायतं प्रकाशकत्व शब्दवाच्यत्वं प्रकाशकशब्दवाच्यत्वम् इति अर्थः स्वीक्रियते चेत् तदपि वक्तुं न शक्यते इति आयातम्। एवञ्च हेतुः तत्र कः इति प्रश्नः तथैव अस्ति। तथा च एतादृशहेतुना अज्ञानपूर्वकत्वं साधयितुं न शक्यते एव। एवमेव दृष्टान्तोपि न युज्यते एव। कुतः चेत् दृष्टान्तः तत्र प्रथमोत्पन्न अंधकारे प्रथमोत्पन्न दीपप्रभावत इति दृष्टान्तः कृतः। तत्र प्रथमपदं किमर्थं? कुतः चेत् अंधकारे उत्पन्न दीपप्रभावत इत्येव अलं। कुतः चेत् अंधकारे
एकवारमेव दीपस्य प्रभा दीपप्रभा भवति। द्वितीयप्रभया अन्धकारः नाम अन्धकारे इति कथनेनैव द्वितीयप्रभया प्रसक्तेव तत् नास्त्येव। अन्धकारे एकवारं प्रभायाः संयोगः भवति न पुनः द्विवारम्। एवञ्च प्रथमोत्पन्न इति प्रथमपदस्य वैयत्तं स्यात् इति इत्यादि तत्र दोषः वक्तुं शक्यते। एवञ्च एतादृश अनुमानेन विवादगोचरापन्नं प्रमाणज्ञानं स्वप्राग्भावव्यतिरिक्त स्वविषयावरण स्वनिवर्त्य स्वदेशगतवस्तुन्तरपूरकम् अप्रकाशत प्रकाशकत्वात् इति प्रथमोत्पन्न अन्धकारे प्रथमोत्पन्न जीवप्रभावत् इति अनुमानेनापि तत्र अज्ञानसिद्धिः न भवत्येव। एवञ्च प्रमाणचतुष्टयेन अज्ञानसिद्धिः न भवति। तथा च किमायतम् अज्ञानं नास्ति, प्रमाणं नास्ति, अज्ञानं नास्ति इत्यायतं। तथा च आचार्यैः यद् वाक्यमुक्तम् अज्ञानाभावतः शास्त्रं सर्वं व्यक्ति भविष्यति उक्तं तद् युज्यते एव। तथा च दोषः नास्ति। कृष्णार्पणमस्तु। ಪರಮ ಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರು ಸರ್ವಮೂಲದಲ್ಲಿ ಬರುವಂತಹ ಉದ್ಗ್ರಂಥವಾದಂತಹ ಅನುವ್ಯಾಖ್ಯಾನ ಟೀಕಾವಾದಂತಹ ಸುಧಾದ ಪಾಠವನ್ನು ಗುರುಗಳು ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ಯದ್ಯಪಿ ಇವತ್ತು ಹೇಳಿದ್ದು ನಾನು ಪ್ರಾಯಃ ಜಿಜ್ಞಾಸಾದಿಗಳ ವಿಷಯ ಅಂತ ಮಾತ್ರ, ಆದರೆ ಬಂದದ್ದು ಪೂರ್ಣವಾಗಿ ನ್ಯಾಯಮತದ್ದೇ. ಯಾಕೆ ತೆಗೆದುಕೊಂಡು ಹೇಳಬೇಕಾದರೆ ಈ ಒಂದು ಅನುಮಾನಕ್ಕೆ, ಅಂದರೆ ಆ ಪೂರ್ವಪಕ್ಷಕಾರರು ಮಾಡುವಂತಹ ಅನುಮಾನಕ್ಕೆ ಸುಧಾಕಾರರು ಕೆಲವೊಂದು ಮಾತ್ರ ವಿಶೇಷವಾಗಿ ಹೇಳಿರ್ತಾರೆ. ಆದರೆ ಸೂಚ್ಯವಾಗಿ ಇಷ್ಟು ವಿಚಾರ ಉಂಟೆಂಬುದನ್ನು, ಅಂದರೆ ಅವರ ಆ ಶಬ್ದಗಳಿಗೆ ಇಷ್ಟು ಅರ್ಥ ಉಂಟೆಂಬುದನ್ನು ಪರಿಮಳಾದಿ ಬೇರೆ ಬೇರೆ ಗ್ರಂಥ ನಮಗೆ ತಿಳಿಸ್ತಾರೆ. ಅದರಿಂದಾಗಿ ಆ ಸುಧಾಕಿರುವಂಥ ಮಹತ್ವ ನಮಗೆ ನಾವು ನೋಡಬಹುದು. ಹೀಗೆ ಆ ಒಂದು ಉದ್ದೇಶ ಇಟ್ಟುಕೊಂಡು ಆ ಅನುಮಾನಕ್ಕೆ ಎಷ್ಟು ದೋಷ ಉಂಟು ನಾವು ಹೇಳ್ತಾ ಬಂದದ್ದು ಬಿಟ್ಟು ಅದು ಸುಧಾದ ಪಂಕ್ತಿ ಬಿಟ್ಟಿದ್ದೇನೆ ಅಂತ ಹಾಗೆ ಅರ್ಥ ಮಾಡೋದು ಬೇಡ. ಅದರಿಂದಾಗಿ ಇದು ಅಂದರೆ ಜಿಜ್ಞಾಸ ಅಧಿಕರಣದ ಸುಧಾದ ಇದು ಅಂಗವಾಗಿ ಇರುವಂಥದ್ದು ಈ ನ್ಯಾಯಮತ ಗುರುಗಳು ಯಾವತ್ತೂ ಹೇಳುವಂಥದ್ದು. ಅದು ಸುಧಾ ಹೇಗೆನೋ ಇದು ಅಣುಸುಧಾ, ಅಂದರೆ ಒಂದು ರೀತಿಯಲ್ಲಿ ವ್ಯಾಖ್ಯಾನ ರೂಪವಾಗಿರುವಂಥದ್ದು. ಆ ಸುಧಾಗೆ ವ್ಯಾಖ್ಯಾನ ರೂಪವಾಗಿರುವಂಥದ್ದು ಈ ನ್ಯಾಯಾಮೃತ. ಅದರಿಂದಾಗಿ ಅಂತಹ ನ್ಯಾಯಾಮೃತದಲ್ಲಿ ಬಂದಂತಹ ವಿಚಾರ ಇಟ್ಟುಕೊಂಡು ಸುಧಾದ ಒಂದು ವಾಕ್ಯ ಇಟ್ಟುಕೊಂಡು ಇವತ್ತಿನ ಅನುವಾದ ಮಾಡಿದ್ದೇನೆ. ಇದು ನಾನು ಮಾಡಿದ್ದು ಅಂತ ಅಷ್ಟೇ. ಯಾಕೆಂದರೆ ಹೇಳಬೇಕಾದರೆ ಮಾಡಿಸಿದ್ದು ಗುರುಗಳೇ. ಅಷ್ಟು ಪಾಠ ಮಾಡಿ ಸಮಯ ಇಲ್ಲದಿದ್ದರೂ ಕೂಡ ನನಗೆ ಸಮಯ ಮಾಡಿಕೊಂಡು ವಿಶೇಷವಾಗಿ ಪಾಠ ಮಾಡಿ ಅನುಗ್ರಹ ಮಾಡಿದ್ದಾರೆ. ಅದನ್ನಾಗಿ ಆ ಗುರುಗಳಿಂದಾಗಿ ಇನ್ನೂ ನಮಗೆ ಇನ್ನೂ ಹೆಚ್ಚಿನ ಜ್ಞಾನ ಬರಲಿ. ತುಂಬ ತಪ್ಪುಗಳು ಇದರಲ್ಲಿ ಇರ್ಬೋದು, ವ್ಯಾಕರಣ ದೋಷ ತುಂಬ ಉಂಟು, ನನ್ನ ಸ್ವ ದೋಷ ಅದು. ಆದರೆ ಹೇಳಿದಂತಹ ಮಾತು ಎಲ್ಲವೂ ಕೂಡ ಗುರುಗಳ ಅನುಗ್ರಹದಿಂದ ಬಂದದ್ದು. ಅಂತಹ ಗುರುಗಳಿಂದ ಇನ್ನೂ ಹೆಚ್ಚಿನ ಜ್ಞಾನ ನನಗೆ ಬರಲಿ. ಹಾಗೆಯೇ ಆ ಒಂದು ಮುಖ್ಯವಾಗಿ ಸನ್ಯಾಸತ್ವದ ಮೊದಲ ಒಂದು ಉದ್ದೇಶ ಹೇಳಬೇಕಾದರೆ ಜ್ಞಾನ ಪ್ರಸಾರ ಮಾಡಬೇಕೆಂಬ ಉದ್ದೇಶ. ಅದು ನನ್ನಿಂದ ಆ ಗುರುಗಳು ಮಾಡಿಸಲಿ ಈ ಸಂಬಂಧ ಹೇಳ್ತಾ, ಅಂತಹ ಸಾಮರ್ಥ್ಯ ನನಗೆ ಆ ಗುರುಗಳು ಕೊಡಲಿ ಅಂತ ಹೇಳ್ತಾ ಎಲ್ಲ ಗುರುಗಳಿಗೂ ಕೂಡ ನಮಸ್ಕಾರವನ್ನು ಮಾಡ್ತಾ ಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು. ಹಾಗೆಯೇ ಸುಧಾಮಂಗಳದ ವಿದ್ಯಾರ್ಥಿಗಳು ಇಲ್ಲಿದ್ದಾರೆ, ಅವರಿಗೂ ಕೂಡ ಅವರು ಕೂಡ ಮುಂದೆ ಇದೇ ತಾವು ಏನು ಕಲಿತಿದ್ದಾರೋ ಅದನ್ನು ಮುಂದಿನವರಿಗೆ ಪಾಠ ಮಾಡಿ ಅವರನ್ನು ಪರೀಕ್ಷೆಗೆ ತಯಾರು ಮಾಡುವಂಥ ಸಾಮರ್ಥ್ಯ ಅವರಿಗೆ ಬರಲಿ ಎಂಬುದಾಗಿ ಹೇಳ್ತಾ ಎಲ್ಲರಿಗೂ ಆ ಭಗವಂತನ ಅನುಗ್ರಹವಾಗಲಿ ಅಂತ ಹೇಳ್ತಾ ಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು. ಪರಮ ಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರು ಸಾರಂಗಪಾಣಿಯ ಪಾದದ ಅಡಿಯಲ್ಲಿ ಕಾವೇರಿ ಮತ್ತು ಗಂಗೆ ಎರಡೂ ಇದೆ. ಅಲ್ಲಿ ನೀವು ನೋಡಿರ್ಬೋದು, ಅಲ್ಲಿ ಅರ್ಚಕರು ತೋರಿಸಿರ್ತಾರೆ. ಅಲ್ಲಿ ಇಬ್ಬರ ಪ್ರತೀಕಗಳು ಇದೆ, ಕಾವೇರಿ ಮತ್ತು ಗಂಗೆಯ ಪ್ರತೀಕ. ಅದು ವೇದಿಕೆಯ ತನಕ ವಾಗ್ಗಂಗೆ ಇವತ್ತು ಹರಿದು ಬಂದಿದ್ದಾಳೆ ಪರಮ ಪೂಜ್ಯ ಶ್ರೀಪಾದರ ಮೂಲಕ. ಅದು ತ್ರಿವೇಣಿ ಸಂಗಮ ಇವತ್ತಾಗಿದೆ. ಅದ್ಭುತವಾದ ಅನುವಾದವನ್ನು ಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರು ನಿರರ್ಗಳವಾಗಿ ಯಾವುದೇ ಪುಸ್ತಕ ನಿರಪೇಕ್ಷವಾಗಿ ಇದು ಗುರುಗಳ ಅನುಗ್ರಹ ಅವರ ಮೇಲೆ ವಿಶೇಷವಾಗಿದೆ ಅನ್ನುವುದಕ್ಕೆ ಇದು ಸಾಕ್ಷಿಯಾಗಿದೆ. ಅವರು ಆಶ್ರಮ ಆದಂದಿನಿಂದ ಹಿಡಿದು ಇಲ್ಲಿಯ ತನಕ ಪೂಜ್ಯ ಪಲಿಮಾರು ಶ್ರೀಪಾದಂಗಳವರು, ಹಿರಿಯ ಶ್ರೀಪಾದಂಗಳವರು ಒಂದು ದಿವಸವೂ ಪಾಠ ಬಿಟ್ಟಿಲ್ಲ. ಅವರಿಗೆ ಪಾಠ್ಯ ಅನಿವಾರ್ಯ ಆದ್ದರಿಂದಾಗಿ ಅವತ್ತು ಚಿಂತನೆ ಮಾಡ್ತಾ ಇದ್ದರು ಸ್ವಾಮಿಗಳು ಅಷ್ಟೇ ಹೊರತು ಒಂದು ದಿವಸವೂ ಪಾಠ ಬಿಟ್ಟಿಲ್ಲ. ಆಶ್ರಮ ಆದ ಆರಂಭದ ದಿವಸ ಅವರು ನ್ಯಾಯಶಾಸ್ತ್ರ ಅನುವಾದ ಮಾಡಿದರು. ಆ ವೇದಿಕೆಯಲ್ಲಿ, ರಾಜಾಂಗಣದ ವೇದಿಕೆಯಲ್ಲಿ ಅನುವಾದ, ಅಲ್ಲಿ ಪೂಜ್ಯ ಶ್ರೀಪಾದಗಳ ಮೂಲಕ ತರ್ಕ ಸಂಗ್ರಹ ಅನುವಾದವಾಗಿತ್ತು. ಪರಮ ಪೂಜ್ಯ ಹಿರಿಯ ಪೇಜಾವರ ಶ್ರೀಪಾದಂಗಳವರು ಅವರ ಅನುವಾದ ಕೇಳಿ ಭಾರೀ ಸಂತೋಷಪಟ್ಟು, ನಾನು ನಿಮ್ಮ ಮೂಲಕ ಸುಧಾ ಅನುವಾದವೂ ಕೇಳ್ತೀನಿ ಅಂತ ಅವರು ಹೇಳಿದರು. ಅವರು ಒಂದು ರೂಪದಲ್ಲಿ ಪೇಜಾವರ ಶ್ರೀಪಾದಂಗಳವರ ಕಿರಿಯರ ನಮ್ಮ ಪೂಜ್ಯ ಶ್ರೀಪಾದರ ಹೃದಯದಲ್ಲಿ ಪೇಜಾವರ ಸ್ವಾಮಿಗಳು ಇವತ್ತೂ ಕೂಡ ವಿಶ್ವೇಶತೀರ್ಥರು ಇದ್ದಾರೆ. ಅವರು ಒಂದು ರೂಪದಲ್ಲಿ ಬಂದು ಕೇಳಿದ್ದಾರೆ, ಸಂತೋಷಪಟ್ಟಿದ್ದಾರೆ ಅಂತ ಅದಕ್ಕೆ ಸೂಚನೆಯಾಗಿ ಪೇಜಾವರ ಶ್ರೀಪಾದಂಗಳವರು ಇವತ್ತು ಇಲ್ಲಿ ಆಗಮಿಸಿದ್ದಾರೆ. ಅವ್ರಿಗೂ ಕೂಡ ಶ್ರೀಮಠದ ಪರವಾಗಿ ಸ್ವಾಗತವನ್ನು ಕೋರ್ತೇನೆ. ಹಾಗೆ ಶ್ರೀಪಾದರಾಜ ಮಠಾಧೀಶರು ಮತ್ತು ಮಾಧವ ತೀರ್ಥ ಸಂಸ್ಥಾನದ ಶ್ರೀಪಾದಂಗಳವರು, ಕಣ್ವ ಮಠದ ಶ್ರೀಪಾದಂಗಳವರು ಕೂಡ ಆಗಮಿಸಿದ್ದಾರೆ ವೇದಿಕೆಗೆ. ಅವ್ರಿಗೂ ಕೂಡ ಶ್ರೀಮಠದ ಪರವಾಗಿ ಸ್ವಾಗತವನ್ನು ಕೋರ್ತೀನಿ. ಮುಂದೆ ಈಗ ವಿದ್ಯಾರ್ಥಿಗಳಿಂದ ವೇದಘೋಷ, ಯೋಗದೀಪಿಕಾ ವಿದ್ಯಾರ್ಥಿಗಳಿಂದ ವೇದಘೋಷ.
ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಓಂ ತದ್ವಿಷ್ಣೋರ್ವಿಷ್ಣೋಸ್ತಸ್ತದ್ವಿಷ್ಣೋಃ ಪರಮಂ ಪರಮಂ ವಿಷ್ಣೋಸ್ತತ್ತದ್ವಿಷ್ಣೋಃ ಪರಮಂ ವಿಷ್ಣೋಃ ಪರಮಂ ಪರಮಂ ವಿಷ್ಣೋರ್ವಿಷ್ಣೋಃ ಪರಮಂ ಪದಂ ಪದಂ ಪರಮಂ ವಿಷ್ಣೋಃ ಪರಮಂ ಪದಂ ಪರಮಂ ಪದಂ ಪದಂ ಪರಮಂ ಪರಮಂ ಪದಂ ಸದಾ ಸದಾ ಪದಂ ಪರಮಂ ಪರಮಂ ಸದಾ ಪದಂ ಸದಾ ಸದಾ ಪದಂ ಪದಂ ಸದಾ ಪಶ್ಯಂತಿ ಪಶ್ಯಂತಿ ಸದಾ ಪದಂ ಪದಂ ಸದಾ ಪಶ್ಯಂತಿ ಸದಾ ಪಶ್ಯಂತಿ ಪಶ್ಯಂತಿ ಸದಾ ಸದಾ ಪಶ್ಯಂತಿ ಸೂರಯಃ ಸೂರಯಃ ಪಶ್ಯಂತಿ ಸದಾ ಸದಾ ಪಶ್ಯಂತಿ ಸೂರಯಾಃ ಪಶ್ಯಂತಿ ಸೂರಯಃ ಸೂರಯಃ ಪಶ್ಯಂತಿ ಪಶ್ಯಂತಿ ಸೂರಯಾಃ ಸೂರಯದಿತಿ ಸೂರಯಾಃ ದಿವಿ ಇವ ಚಕ್ಷುಶ್ಚಕ್ಷುರ್ದಿವಿ ಇವ ದಿವಿ ಇವ ಚಕ್ಷುರಾತಾತಮಾತಾತಂ ಚಕ್ಷುರ್ದಿವಿ ಇವ ಚಕ್ಷುರಾತಾತಂ ದಿವಿ ಇವೇತಿ ದಿವಿ ಇವ ಚಕ್ಷುರಾತಾತಮಾತಾತಂ ಚಕ್ಷುಶ್ಚಕ್ಷುರಾತಾತಂ ಆತಾತಮಿತ್ಯಾತಾತಂ. ಓಂ ತದ್ವಿಷ್ಣೋಃ ಪರಮಂ ಪದಂ ಸದಾ ಪಶ್ಯಂತಿ ಸೂರಯಾಃ ದಿವಿ ಇವ ಚಕ್ಷುರಾತಾತಂ. ಹರಿ ಓಂ. ಪರಮ ಪೂಜ್ಯ ಶ್ರೀ ವಿದ್ಯಾಧೀಶತೀರ್ಥ ಶ್ರೀಪಾದಂಗಳವರು ಪಲಿಮಾರು ಮಠದ ಪರಂಪರೆಯಲ್ಲಿ ಮಂಗಳಾಷ್ಟಕವನ್ನು ರಚನೆ ಮಾಡಿದ ರಾಜರಾಜೇಶ್ವರ ತೀರ್ಥ ಶ್ರೀಪಾದಂಗಳವರ ಪೀಠದಲ್ಲಿ ಪರಮಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರು ಅಲಂಕರಿಸಿದ್ದಾರೆ. ಆ ರಾಜರಾಜೇಶ್ವರ ತೀರ್ಥರ ಪರಂಪರೆ ಹೇಗಿದೆ ಅಂತಂದರೆ ಅವರ ಅನುಗ್ರಹ ಪೂರ್ಣ ವಿದ್ಯಾಧೀಶ ತೀರ್ಥ ಶ್ರೀಪಾದಂಗಳವರ ಮೇಲೆ ಇದೆ. ಅವರು ಮಾಡಿರುವ ಅಪೂರ್ವ ಗ್ರಂಥಗಳು ರಾಜರಾಜೇಶ್ವರ ತೀರ್ಥರು ಕೆಲವೇ ವರ್ಷಗಳಲ್ಲಿ ಅವರು ಮಾಡಿದ ಸಾಧನೆ ಅತ್ಯದ್ಭುತವಾದದ್ದು. ಅದರಲ್ಲಿ ಇವತ್ತು ಎಲ್ಲರೂ ಮಂಗಳ ಕಾರ್ಯದಲ್ಲಿ ರಾಜರಾಜೇಶ್ವರ ತೀರ್ಥರನ್ನು ನೆನೆಸಲೇಬೇಕು. ಅದು ಮಂಗಳಾಷ್ಟಕವನ್ನು ರಚನೆ ಮಾಡಿದ್ದಾರೆ. ಲಕ್ಷ್ಮೀರ್ಯಸ್ಯ ಪರಿಗ್ರಹ ಕಮಲವು ಅಂತ ಅವರು ಪಲಿಮಾರು ಮಠದ ಪರಂಪರೆಯಲ್ಲಿ ಬಂದವರು ರಾಜರಾಜೇಶ್ವರ ತೀರ್ಥರು. ಆ ಪರಂಪರೆಯಲ್ಲಿ ಬಂದ ಅವರ ಅನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾದ ಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರು ವಿದ್ಯಾಧೀಶ ತೀರ್ಥ ಶ್ರೀಪಾದಂಗಳವರು ಅನೇಕ ಮಂಗಳಾಷ್ಟಗಳನ್ನು ರಚನೆ ಮಾಡಿದ್ದಾರೆ. ಅಪೂರ್ವ ಮಂಗಳಾಷ್ಟಕ, ದೇವರ ಬಗ್ಗೆ, ಅವರ ಗುರುಗಳ ಬಗ್ಗೆ, ವಿದ್ಯಾಮಾನ್ಯ ತೀರ್ಥರ ಬಗ್ಗೆ ಒಂದು ಮಂಗಳಾಷ್ಟಕವನ್ನು ರಚನೆ ಮಾಡಿದ್ದಾರೆ. ಹಾಗೆ ಇವತ್ತು ತುಂಬ ಪ್ರಸ್ತುತವಾದ ಶ್ರೀಮನ್ಯಾಯಸುಧಾ ಗ್ರಂಥದ ಮೇಲೆ ಒಂದು ಮಂಗಳಾಷ್ಟಕವನ್ನು ಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರು ರಚನೆ ಮಾಡಿದ್ದಾರೆ. ಅಪೂರ್ವವಾದ ಮಂಗಳಾಷ್ಟಕ, ಅದರ ಸಮರ್ಪಣೆ ನ್ಯಾಯಸುಧಾ ಮಂಗಲದ ಈ ಸಾರಂಗಪಾಣಿಯ ದಿವ್ಯ ಸನ್ನಿಧಾನದಲ್ಲಿ ಸಮರ್ಪಣೆ ಆಗ್ತಾ ಇದೆ. ಅದನ್ನು ರಾಗಬದ್ಧವಾಗಿ ಹಾಡಲಿಕ್ಕೆ ಪುಷ್ಕರಾಚಾರ್ಯರು ಬಂದಿದ್ದಾರೆ. ಅವರು ಅದನ್ನು ಮಂಗಳಾಷ್ಟಕವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಬೇಕು ಅಂತ ಕೇಳ್ಕೊಂಡು श्रीवेदोपनिषत्कणस्य परविद्यात्वस्य सम्पादक न्यायावेदकसूत्रवृन्दपरविद्यात्वस्य संसाधिका गायत्री शतजापि पुण्यवितरत्सूत्राक्षररजोत्वपा
प्राणेशाप्तजयेन्द्रधीमथनजा कुर्यात् सुधामङ्गलम् स्वीयमते सुयुक्ति तदभावा वेदिकाह्लादिका श्रीन्यायामृतचन्द्रिका परिमलभ्राजिष्णुवाक्यार्थदा विद्याधीशपवादिराज गुरुवर्धप्रदीपोज्ज्वला श्रीमद्वेषजयेन्द्रधीमथनजा कुर्यात् सुधामङ्गलम् लक्ष्मीमन्त्रसुसम्पुटा बुधहृदो ह्लादैकदा भूतिदा माध्वग्रन्थसुसङ्गतार्थकथने बद्धादरा सुन्दरा भाष्यस्थाक्षरसौष्ठवैकमतिगा मानैकमान्यार्थदा व्यासाचार्यजयेन्द्रधीमथनजा कुर्यात् सुधामङ्गलम् बाह्वष्टद्वयनारसिंहसदृशी ब्रह्मैक्यवादी बभित स्वीयाध्यायचतुष्कचिन्तनरतानन्दान्तसर्वार्थदा श्रुत्यर्थाज्जवयुक्तिबोधककृतिर्मत्यैक्यसन्दायिनी पूर्णप्रज्ञजयेन्द्रधीमथनजा कुर्यात् सुधामङ्गलम् स्वैकैकाक्षरभाव्यभावबहुला व्यर्थाक्षरो नैव सा व्याख्याराशिसुशोभिमेरुसुकृतिः दुर्ज्ञेयगाम्भीर्यभाक् चत्वाद्यक्षरभाववैभवरता देवैकगम्यार्थयुक् श्रीप्राणेशजयेन्द्रधीमथनजा कुर्यात् सुधामङ्गलम् बहुवार्थाश्रयमूलभावघटिकानेकार्थसंयोजना ख्यातात्मीयबहुज्ञतापदलसद्वाक्यप्रमाणोर्जिता शब्दज्ञाग्रिमपाणिनीष्टजनिकर्तुः सूत्रवाच्यान्तरा मध्वाचार्यजयेन्द्रधीमथनजा कुर्यात् सुधामङ्गलम् पञ्चाख्यातिकथित्ववादविलसद्दक्षानुवादावली तत्तत्खण्डनमण्डनाञ्चनचरणध्येयार्थनीराजिनी माधुर्यान्तरवाचकाद्नपरवाणी निन्दनैनो मतिः सूत्राचार्यजयेन्द्रधीमथनजा कुर्यात् सुधामङ्गलम् शब्दाब्धौ हनुमान् परार्थकथने शुक्रस्सुयुक्तौ गुरुः वाग्झर्यां शुभजाह्नवी प्रपथने दुर्वादिनां वायुजः श्रीविद्यासु सरस्वती हरिपरा सारस्वते वाङ्मये टीकाचार्यजयेन्द्रधीमथनजा कुर्यात् सुधामङ्गलम् श्रीमध्वाच्युतरामकृष्णभजक श्रीराजराजेश्वर विद्यामान्ययतीन्द्रशिष्यकथितं तत्प्रेरणाप्रेरितं विद्याधीशकृताष्टकं सुपठतां सर्वार्थचिन्तामणिः व्यासाचार्यजयेन्द्रशास्त्रसुरतिं दद्यात् सदा मङ्गलम् पृष्ठगुभाष्यभीमाढ्यः सूत्रकृष्णसुसारथिः सुधापार्थः परो व्याख्या कुरुसेनानमीमरत् सूत्रबद्धसुवर्णाश्वाढ्यानुव्याख्यारथादृशः वेदवेदान्तसाम्राज्ये श्रीकृष्णं प्रत्यतिष्ठिपत् वेदवेदान्तसाम्राज्ये श्रीकृष्णं प्रत्यतिष्ठिपत् वेदवेदान्तसाम्राज्ये श्रीकृष्णं प्रत्यतिष्ठिपत् आ आ आ
ಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರ ಈ ಮಂಗಲ ಮಹೋತ್ಸವದ ಸಂದರ್ಭದಲ್ಲಿ ನಾವೆಲ್ಲರೂ ಸುಧಾ ಮಂಗಲದ ಮಂಗಳಾಷ್ಟಕವನ್ನು ಕೇಳಿ ನಮ್ಮ ಜೀವನವೇ ಮಂಗಲಮಯವಾಗಿದೆ. ಆ ರೀತಿಯಲ್ಲಿ ಪರಮ ಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರು ಅತಿ ಸುಂದರವಾದ ಅಪೂರ್ವವಾದ ಶಬ್ದ ಜೋಡಣೆಗಳ ಮೂಲಕ ಗುರುಗಳ ಸನ್ನಿಧಾನದಲ್ಲಿ ಆ ಮಂಗಳಾಷ್ಟಕವನ್ನು ಅರ್ಪಣೆ ಮಾಡಿದ್ದಾರೆ. ಇವತ್ತು ಸಾರಂಗಪಾಣಿ ಅದನ್ನು ಕೇಳಿ ಪೂಜ್ಯ ಶ್ರೀಪಾದರ ಮಂಗಳಾಷ್ಟಕ ನಾನು ಮುಂದೆ ಕೇಳಬೇಕು ಅಂತ ಮಲಗೇ ಬಿಟ್ಟಿದ್ದಾನೆ ಮೊದಲೇ. ಅಷ್ಟು ವಿಶಿಷ್ಟವಾದ ರೀತಿಯಲ್ಲಿ ಪೂಜ್ಯ ಶ್ರೀಪಾದರು ಗುರುಗಳಿಗೆ ಆ ಮಂಗಲಾಷ್ಟಕವನ್ನು ಅರ್ಪಣೆ ಮಾಡಿದ್ದಾರೆ. ನಮ್ಮೆಲ್ಲರಿಗೂ ಅದು ಜೀವನದಲ್ಲಿ ಮಂಗಲ ಅಂತ ಈ ಸಂದರ್ಭದಲ್ಲಿ ಹೇಳ್ತಾ ಮುಂದಿನ ಕಾರ್ಯಕ್ರಮ ಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರ ಅನುವಾದಕ್ಕೆ ಮುಂಚೆ ಶ್ರೀನಿವಾಸ ಅವರ ಮಂಗಲದ ಮೆಚ್ಚುಗೆಯನ್ನು ತೋರಿಸಲಿಕ್ಕೋಸ್ಕರ ಪ್ರಸಾದ ರೂಪದಲ್ಲಿ ಶ್ರೀನಿವಾಸ ಇವತ್ತು ಈ ವೇದಿಕೆಗೆ ಬಂದಿದ್ದಾನೆ. ನಮ್ಮ ಮನೋಹರ್ ಅವರು ಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳವರಿಗೆ ತಿರುಪತಿಯ ಶ್ರೀನಿವಾಸನ ಪ್ರಸಾದವನ್ನು ಈ ಸಂದರ್ಭದಲ್ಲಿ ನೀಡಬೇಕು ಅಂತ ಅವರಲ್ಲಿ ಕೇಳ್ಕೊಳ್ತೀನಿ. ಆನಂದ ತೀರ್ಥವರದೇ ದಾನವಾರಣ್ಯ ಪಾವಕೆ ದಾಯನಿ ಸರ್ವೇಶೇ ಶ್ರೀನಿವಾಸೈಸ್ತು ಮೇಮನ ಕಲ್ಯಾಣಾದ್ಭುತಗಾತ್ರಾಯ ಕಾಮಿತಾರ್ಥಪ್ರದಾಯಿನಿ ಶ್ರೀಮದ್ ವೆಂಕಟನಾಥಾಯ ಶ್ರೀನಿವಾಸಾಯ ತೇ ನಮಃ. ಪರಮ ಪೂಜ್ಯ ಗುರುಗಳು ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಗಳ ಅನುಗ್ರಹಕ್ಕೆ ಪೂರ್ಣ ಪಾತ್ರರು. ಆ ದೃಷ್ಟಿಯಲ್ಲಿ ಇವತ್ತು ಈ ಸುಧಾಮಂಗಲಕ್ಕೆ ರಾಘವೇಂದ್ರ ಸ್ವಾಮಿಗಳ ಪ್ರಸಾದವನ್ನು ಕೂಡ ನಮ್ಮ ಪರಿಮಳಾಚಾರ್ಯರು ಮಂತ್ರಾಲಯದಿಂದ ತೆಗೆದುಕೊಂಡು ಬಂದು ಗುರುಗಳಿಗೆ ಅರ್ಪಣೆ ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ಅವರು ಕೂಡ ಬಂದು ವೇದಿಕೆಗೆ ಪೂಜ್ಯ ಎಲ್ಲ ಶ್ರೀಪಾದಂಗಳವರಿಗೆ ಮಂತ್ರಾಲಯ ಪ್ರಭುಗಳ ಪ್ರಸಾದವನ್ನು ನೀಡಬೇಕು ಅಂತ ಕೇಳ್ಕೊಳ್ತೀನಿ. ಪೂಜ್ಯ ಶ್ರೀಪಾದರು ರಚನೆ ಮಾಡಿದ ಮಂಗಳಾಷ್ಟಕ ಯೂಟ್ಯೂಬ್ ಮೂಲಕ ಅದು ಸಿಗ್ತಾ ಇದೆ. ಕೇಳುವ ಆಸಕ್ತರು ಅದನ್ನು ನಿತ್ಯ ಪ್ರಾತಃ ಕಾಲದಲ್ಲಿ ಅದನ್ನು ಕೇಳಿ ಧನ್ಯರಾಗಬೇಕು ಅಂತ ಈ ಸಂದರ್ಭದಲ್ಲಿ ಕೇಳ್ಕೊಳ್ತೀನಿ. ಪರಮ ಪೂಜ್ಯ ಶ್ರೀ ಶ್ರೀ ವಿದ್ಯಾಧೀಶ ತೀರ್ಥ ಶ್ರೀಪಾದಂಗಳವರ ಮಂಗಲದ ಅನುವಾದ ಕಾರ್ಯಕ್ರಮ ಆರಂಭವಾಗ್ತಾ ಇದೆ. ಪೂಜ್ಯ ಶ್ರೀಪಾದಂಗಳಲ್ಲಿ ವಿಶೇಷವಾಗಿ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತಾ ಅವರು ಮಂಗಲದ ಅನುವಾದವನ್ನು ಆರಂಭ ಮಾಡಬೇಕು ಅಂತ ಅವರಲ್ಲಿ ಭಕ್ತಿಪೂರ್ವಕವಾಗಿ ಪ್ರಣಾಮಗಳೊಂದಿಗೆ ಅವರಲ್ಲಿ ಪ್ರಾರ್ಥನೆ ಮಾಡಿಕೊಳ್ತೀನಿ. ಈಗಾಗಲೇ ವ್ಯಾಸರಾಜ ಮಠಾಧೀಶರಾದ ಶ್ರೀ ಶ್ರೀ ಶ್ರೀಶತೀರ್ಥ ಶ್ರೀಪಾದಂಗಳವರು ವೇದಿಕೆಗೆ ಆಗಮಿಸಿದ್ದಾರೆ. ಅವರಿಗೂ ಕೂಡ ಭಕ್ತಿಪೂರ್ವಕವಾಗಿ ಶ್ರೀಮಠದ ಪರವಾಗಿ ಸ್ವಾಗತವನ್ನು ಕೋರ್ತೀನಿ. ಎಲ್ಲ ಸದ್ಭಕ್ತರು ಕೂಡ ನಿಶಬ್ದವಾಗಿ ಹಿಂದೆ ಯಾರೂ ಕೂಡ ಮಾತನಾಡದಂತೆ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗವಹಿಸಬೇಕು. ಪೂಜ್ಯ ಕೃಷ್ಣಾಪುರ ಮಠದ ಶ್ರೀಪಾದಂಗಳವರು ಕೂಡ ಆಗಮಿಸಿದ್ದಾರೆ. ಅವರಿಗೂ ಕೂಡ ಭಕ್ತಿಪೂರ್ವಕವಾದ ಪ್ರಣಾಮಗಳು.